ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। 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 ॐ
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षे यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान्
मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षी यमामर्तात्।
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिमबन्धनान् मृत्युर्मोक्षयमामर्तात्। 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 ॐ त्र्यम्बकं
यजामहे